वासुदेवाय श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिहे विवस्वामृतमेतदेव गोविंद दामोदर माधवे ते। श्री बामन महापुराण अथ 85वां अध्याय सारस्वत स्तोत्र के संदर्भ में विष्णु पुंजर स्तोत्र सारस्वत स्तव कथन प्रसंग में राक्षस वृत्तांत राक्षस ग्रस्त मुनि की अग्नि प्रार्थना सारस्वत स्तोत्र और मुनि द्वारा राक्षस को उपदेश। पुलस्ते उवाच कशिदासि द्विजा द्रोधा पिशुन क्षत्रिया धम परपीडा रुचि क्षुद्र स्वभावादपि निर्घृण प्रयासिता सदा तेन पितृदेव द्विजातय सत्वायुषी परीक्षणे जगे घोरो निशाचर तेनैव कर्मदोषेण स्वयं पापकृतांबर क्रूरश्चक्रे ततो वृत्तिं राक्षसत्वात् विशेषतः तस्य पापरतः सैवं जग्मुर्वर्षशतानि तु तेनैव कर्मदोषेण नान्यं वृत्तिमरोचयत् यमिं पश्यति स त्वं स तं तमादाय राक्षसः चखादरोद कर्मासु बाहुगोचरमागतम् एवं तस्याति दुष्टस्य कुर्वतः प्राणिनां बलं जगाम च महान् कालः परिणामं तथा भयः स कदाचित् तपश्यन्तं ददर्श सरितस्तटे महाभागमूर्ध्वभुजं यथावत् संयतेन्द्रियम्। अनया रक्षया ब्रह्मन् कृतरक्षं तप निधिं योगाचार्यं शुचिं दक्षं वासुदेव परायणं विष्णु प्राच्यां सिद्धाशक्री विष्णुर्दक्षिणतो गदी प्रतीच्यां श्रांगध्री विष्णु खड्गी ममोत्तरे ऋषिकेशो विकोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपी हरिर्भूमौ नारसिंहम्बरे मम क्षुरान्तमलं चक्रं भ्रमते तत् सुदर्शनम् अस्यां सुमाला दुष्प्रेक्षा हन्तुं प्रेत निशाचरान् गदा च यं सहस्राचि रुद्वमन् पावक यथा रक्ष भूत पिशाचान डाकिनीनां च सातने श्रांगं विस्फुजितं चैव वासुदेवस्य मद्रिपून् तिर्यं मनुष्यकुष्माण्ड प्रेतादिन् हन्तशेषतः खड्गधारा ज्वल ज्योत्स्ना निर्धुता ये ममाहिता ते यान्तु सौम्यतां सद्यो गरुडेनेव पन्नगाः ये कुष्माण्डास्तथा यक्ष दैत्या ये च निशाचराः प्रेता पिना विनायकः क्रूरा मनुष्या त्रिमकः खगाः सीमादयो ये पशवो दन्दशुकाश्च पन्नगाः सर्वे भवन्तु मे सौम्य विष्णुचक्र रवाहताः चित्तवृत्तिहरा ये च ये जनः स्मृतिहारकः बलौजसां च हरतार छाया विध्वंसकाश्च ये चोपभोगहर्तारो ये च लक्षणनाशकः कुष्माण्डास्ते प्रणश्यन्तु विष्णुचक्र रवाहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं तथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात्। पृष्ठे पुरस्तादथ दक्षिणोत्तरे विकोणतस्तास्तु जनार्दनो हरिः त्वमिड्यमीशानमनन्तमच्युतं जनार्दनं प्रणीपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परं जगत्स्वरूपश्च स एव केशवः ऋतेन तेनाच्युत नामकीर्तनात् प्रणामसेतु त्रिविधं मम शुभम् इत्यसावात्मरक्षार्थं कृत्वा वै विष्णुपञ्जरं संस्थितोऽसावपि बलि राक्षसः पुष्पुपाद्रवद् ततो द्विजनियुक्तायां रक्षायां रजनीचरः निर्धृतवेग सहसा तस्थौ मासचतुष्टयं यावद् द्विजस्य देवर्षे समाप्तिर्वै समाधितः जाते जप्यावसानेशौ तं ददर्श निशाचरं दीनं हत बलोत्साहं कान्दिशीकं हतौजसं तं दृष्ट्वा कृपयाविष्टः समाश्वास्य निशाचरं पप्रच्छागमने हेतु स चाचष्ट यथा तथं स्वभावमात्मनो द्रष्टुं रक्षया तेजसा छिद्यं कथयित्वा च तद्रक्षः कारणं विविधं ततः प्रसिद्धेत्यब्रवीद विप्रं निर्वीणः स्वेन कर्मणा बहूनि पापानि मया कृतानि बहवो हता बहूनि पापानि मया कृतानि बहवो हता कृतः स्त्रियो मया बह्यो बह्वो विधवः पुत्रवर्जितः अनावशां च सत्त्वाना मल्पकानां क्षया कृतः तस्मात् पापादहं मोक्ष मिच्छामि प्रसादतः पापप्रशमनायालं कुरु मे धर्मदेशनं पापस्यास्य क्षयकर उपदेशं प्रयच्छ मे तस्य तद्वचनं श्रुत्वा राक्षसस्य द्विजोत्तमः वचनं प्राह धर्मात्मा हेतुमच्च शुभासितम् कथं क्रूरस्वभावस्य सतस्तव निशाचर सहसैव समायाता जिज्ञासा धर्मवर्त्मनि राक्षसो उवाच त्वं वै समागतो स्मेद्य क्षिप्तोऽहं रक्षया बलात् तव संसर्गतो ब्रह्मन् जातो निवेद उत्तमः काशा रक्षा न तां वेद्मि वेद्मि नास्याः परायणं यस्या संसर्गम् आसाद्य निर्वेदं प्रापितं परं त्वं कृपां कुरु धर्मज्ञ
मय अनुक्रोशमा भ यथा पापापनोदोमि भवत्वारे यथा तथा कुरु पुनस्तेवाच इत्येव मुक्तः स मुनिस्तदा वै तेन रक्षसा प्रतिवाच महाभागो विमृश्य सुचिरं मुनिः ऋषिरुवाच यन्मामाहोपदेशार्थं निर्विण स्वेन कर्मणा युक्तमेतद्धि पापानां निवृत्तिरुपकारिका परिशेयतधानानां न त्वं धर्मदेशनं तान् स पृच्छति जान् सौम्य ये वै प्रवचने रतः एव मुक्त्वा यौ बिभ्रश्चिन्तामा पोष राक्षस कथम पापापनोदस्य दिति चिन्तानुकूलेन्द्रिय न च खादश सत्वानि क्षुधा संवादितोऽपि सन् षष्ठे षष्ठे तदा काले जन्तुमेकम् भक्षयत् सकदाचित् क्षुधा पर्यटन विपुले भने ददर्शाथ फलाहार मागतं ब्रह्मचारिणं गृहीतो रक्षसा तेन सद्दा मुनिधारकः निराशो जीविते प्राह साम पूर्वं निशाचरं ब्राह्मणो उवाच भोभद्रभूहि यत् कार्यं गृहीतो येन हेतुना तदनु भूहि भद्रन्ते अयमस्मेनुषाधिमां राक्षसो उवाच षष्ठे काले त्वमाहार छुरितस्य समागतः निःश्रीकस्याति पापस्य निर्घृणस्य द्विजाद्रुः ब्राह्मणो उवाच यद्यवश्यं त्वया चाहं भक्षितव्यो निशाचर आयस्यामि तवादेव निवेद्य गुरवे फलम् गुरुवर्थम् एतद् आगत्य यत्फलग्रहणं कृतं ममात्र निष्ठा प्राप्तस्य फलानि विनिवेदितं सत्वमुहूर्तमात्रं मात्रैव प्रतिपालय निवेद्य गुरवे याव दिहा गच्छामि अहं फलं राक्षसो वाच षष्ठी काले न मे ब्रह्मन् कश्चित् ग्रहणमागतः प्रतिमुचे तदेवोऽपि इति मे पापजीविका एव एवात्र एक एवात्र मोक्षस्य तव हेतुषिणु स्वय तद् मुञ्चाम्यह मसं तदीर्थं यदि तद् कुरुते भवान् ब्राह्मणो वाच गुरोर्यन्न विरोधाय यन्न धर्मोपरोधकं तत्करिष्यामि अहं रक्षो यन्यव्रतहरं मम राक्षसो वाच मया निसर्गतो ब्रह्मन् जातिदोषाद् विशेषतः निर्विवेकेन चित्तेन पापकर्म सदा कृतम् आबाल्यान् मम सपापेषु न धर्मेषु रतं मनः तत्पापसंशयान् मोक्षं प्राप्नुयामि येन तद्वद यानि पापानि कर्माणि बालत्वा चरितानि च दुष्टां योनिमिमां प्राप्य तन्मुक्तिं कथयद्विज यद्येतद्वयपुत्रत्वं समाख्यास्य शेषतः ततः क्षुधातान्मत्तास्थं नियतं मोक्षमाप्स्यसि न चेत् तत्पापशीलोः मत्यर्थं च्युत्पिपासितः षष्ठे काले निःसंसात्मा भक्षयिष्यामि निर्घृणः पुनश्च उवाच एवं मुक्तो मुनिसुतस्तेन घोरेण राक्षसा एवं मुक्तो मुनिसुतस्तेन घोरेण राक्षसा चिन्ता मो बाप महति मशक्तस्तद्धीरणे सविमृश्य चिरं विप्रः शरणं जातवेदसं जगाम ज्ञानदानाय संशयं परमं गतः यदि शुश्रूषितो बन्निर्गुरुशुश्रूषणाधनो व्रतानि वा शुचीर्णानि सप्तार्चिः पातु मां ततः न मातरं न पितरं गौरवेण यथा गुरुं सर्वदैवावगच्छामि यथा तथा मां पातु पावगः यथा गुरुं न मनसा कर्मणा वचसा पिबा अवजानामि अहं तेन पातु सत्येन पावगः इत्येवं मनसा सत्यान् पूर्वतः सततां पुनः सप्तार्चिषा समादिष्टा प्रादुरासीत् सरस्वती सा प्रोवाच द्विजसुतं राक्षसग्रहण कुलं मा भैर्द्विजसुता अहं त्वां मोक्षयिष्यामि सङ्कटात् यदस्य रक्षसः श्रेयो जिह्वाग्रे समस्थिता तव तत्सर्वं कथयिष्यामि ततो मोक्षमवाप्स्यसि अदृश्या रक्षसा तेन प्रोक्त्वेथं सा सरस्वती अदर्शनं गतासोऽपि द्विजप्राह निशाचरं ब्राह्मणो उवाच श्रूयतां तव यश्रेयस्तथान्येषां च पापिनां समस्तपापशुद्ध्यर्थं पुण्योपचयदं च यत् प्रातरुत्थाय जप्तव्यं मध्याह्नेन क्षेपि वा असंशयं सदा जप्यो जपतां पुष्टिशान्तितः ॐ हरिं कृष्णं ऋषिकेशं वासुदेवं जनार्दनं प्रणतोऽस्मि जगन्नाथं समये पापं व्यपोहतु चराचरगुरुं नाथं गोविन्दं स्वेशसायिनं प्रणतोऽस्मि परं देवं समये पापं व्यपोहतु शङ्किनं चक्रिणं श्राङ्ग धारिणं सगुरं परं प्रणतोऽस्मि पतिं लक्ष्म्यः समये पापं व्यपोहतु दामोदरमुदाराक्षं पुण्डरीकाक्षमच्युतं प्रणतोऽस्मि स्तुतं स्तुत्यैः समे पापं व्यपोहतु नारायणं नरं सौरिं माधवं मधुसूदनं प्रणतोऽस्मि धराधारं समे पापं व्यपोहतु केशवं च सूर्याक्षं कंसकेशिनिशोधनं प्रणतोऽस्मि महाबाहुं समे पापं व्यपोहतु श्रीवत्सपक्षं श्रीशं श्रीधरं श्रीनिकेतनं प्रणतोऽस्मि श्रीहकान्तं समे पापं व्यपोहतु यमीशं सर्वभूतानां ध्यायन्ति यतयोक्षरं वासुदेवमनिर्देश्यं त्वं अस्मि शरणं गतः।
समस्तालम्बनेभ्योऽयं व्यावृत्य मनसो गतिं ध्यायन्ति वासुदेवाख्यं तमस्मि शरणं गतः सर्वं सर्वभूतं च सर्वस्याधारमीश्वरं वासुदेवं परं ब्रह्म तमस्मि शरणं गतः परमात्मानमव्यक्तं यं प्रयान्ति सुमेधसः कर्मक्षयक्षयं देवं तमस्मि शरणं गतः पुण्यपापविनिर्मुक्ता यं प्रविश्य पुनर्भवं न योगिनः प्राप्नुवन्ति तमस्मि शरणं गतः ब्रह्मा भूत्वा जगत् सर्वं सदैवासुरमानुषं यस्य दत्त्यच्युतो देवा देवस्तमस्मि शरणं गतः ब्रह्मते यस्य भक्तेभ्य शत्रुर्वेदमयं प्रभो बभुः प्रभो पुरातनो जगे तमस्मि शरणं गतः ब्रह्मरूपधरं देवं जगद्विनिन्दनार्दनं स्रष्टृत्वे संस्थितं सृष्टौ प्रणतोऽस्मि सनातनं स्रष्टा भूत्वा स्थितो योगी स्थिता वसुरनसूदनः तमादिपुरुषं विष्णु प्रणतोऽस्मि जनार्दनं धृता महि हता दैत्यः परित्रातास्तथासुराः येन तं विषुमाद्येष्यं प्रणतोऽस्मि जनार्दनम् यज्ञैर्यजन्ति यं विप्रा यज्ञेशं यज्ञभावनं तं यज्ञपुरुषं विष्णुं प्रणतोऽस्मि सनातनं पातालवीथिभूतानि तथा लोकानि हन्ति यः तमन्तपुरुषं रुद्रं प्रणतोऽस्मि सनातनं संभक्षयित्वा सकलं यथा सृष्टमिदं जगत् यो वै नृत्यति रुद्रात्मा प्रणतोऽस्मि जनार्दनं सुरासुराः पितृगणाः यक्षगन्धर्वराक्षसा सम्भूता यस्य देवस्य सर्वगन्तं नमाम्यहं समस्तदेवाः सकला मनुष्याणां च जातयः यस्यां स भूता देवस्य सर्वगन्तं नतोऽस्म्यहं वृक्ष गुल्मादयो यस्य तथा पर पशुमृगादयः एकांश भूता देवस्य सर्वगन्तं नमाम्यहं यस्मान्नान्यत् परं किञ्चित् यस्मिन् सर्वं महात्मने य धर्ममध्यगो अनन्तः सर्वगन्तं नमाम्यहं यथा सर्वेषु भूतेषु गूढोऽग्निरिव दारुषु विषुरेवं तथा पापं त्वं ममाशेषं प्रणश्यतु यथा विषुमयं सर्वं ब्रह्मादि सचराचरं यत्त्वज्ञानपरिच्छेद्यं पापं नश्यतु मे तथा शुभाशुभानि कर्माणि रजसत्तमांसि च अनेकजन्मकर्मोत्थं पापं नश्यतु मे तथा यन्निशायां च यत् प्रातर्यन्मध्याह्नः पराणयोः सन्ध्ययोश्च कृतं पापं कर्मणा मनसा गिरा यत्तिष्ठता यद्व्रजता यच्च शय्यागते न मे कृतं यद् शुभं कर्म कायेन मनसा गिरा अज्ञानतो ज्ञानतो वा मदाचलितमानसे तद् क्षिप्रं विलयं यातु वासुदेवस्य कीर्तनात् परदार परद्रव्य वाञ्छाद्रोहोद्भवं च यद् परपीडोद्भवां निन्दां कुर्वता यन्महात्मनां यच्च भोज्ये तथा पेये भक्षे चोषे विलेहने तदयातुः विलयं त्वये यथा लवणभाजनं यद्बाल्ये यच्च कौ मारे यत्पापं यौवने मम वयपरिणतौ यच्च यच्च जन्मान्तरे कृतं तन्नारायण गोविन्द हरिकृष्णे स कीर्तनात् प्रयातु विलयन्तो ये यथा लवणभाजनं विष्णवे वासुदेवाय हरे केशवाय च जनार्दनाय कृष्णाय नमो भूयो नमो नमः भविष्यन्नरकघ्नाय नम कंसविघातिने हरिश्च केशिचाणुर देवारीक्षेणे नमः कोण्यो बलैर्वञ्चयित्वा त्वामृते वै भविष्यति कोण्यो नाशयति बलात् दर्पं हरिहय भूपतेः कहरिष्यत्यथा न्यो वै सागरे सेतु बन्धनं भविष्यति सग्रीवं कसमात्यपुरः सरं कष्टामृते न्योनन्दस्य गोकुले रतिमेष्यति प्रलम्बपूतनादीनां त्वामृते मधुशोधनं निहन्ताप्यथवा शास्ता देव भविष्यति जपन्नेवं नरः पुण्यं वैष्णवं धर्मोत्तमम् इष्टानिष्टप्रसन्नो ज्ञानतेजं ज्योति वा कृतं चेतिवर्तापं सप्तजन्मान्तराणि वै महापातकसंज्ञं वा तथा चैवोपपातकम् यज्ञादीनि च पुण्यानि जप होमव्रतानि च नाशेत् योगिनां सर्व मां पात्रमिवां वशी नरसंवत्सरं पूर्णं तिलपात्राणि षोडश अहन्यहनियो दद्यात् पठते च तत्समम् अविलुब्ध ब्रह्मचर्यं सम्प्राप्य स्मरणं हरे विष्णुलोकमवाप्नोति सत्यमेतन्मयोदितं यथैतत् सत्यमुक्तं मे न ह्यल्पमपि मे मृषा राक्षस
राक्षसस्त्रस्त सर्वाङ्गं तथा मामेषु मुञ्चतु। पुनश्च उवाच एवमुच्चारितेन मुक्तो विभ्रस्तु राक्षसा अकामेन द्विजो अभूय स्तमः रजनेचरं। ब्राह्मणो उवाच एतद्भद्रमया आख्यातं तव पातकनाशनं विष्णोः सारस्वतं स्तोत्रं यद्विजाय सरस्वती। हुतासरेण प्रहिता मम जिह्वाग्र संस्थिता जगादैनं स्तवं विष्णो सर्वेषां चोपशान्तिद अनेनैव जगन्नाथं त्वमाराधय केशवं ततशापापनोदन्तु स्तुते लप्स्यसि केशवे अहर्निशं ऋषिकेशं सवेनानेन राक्षस अस्तिहि भक्तिं दृढां कृत्वा ततः पापाद् विमोक्ष्यसे स्तुतो हि सर्वपापानि नाशयिष्यत्य संशयं। स्तुतो हि सर्वपापानि नाशयिष्यत्य संशयं। स्तुतो हि भक्त्या नृणां वै सर्वपापहरो हरिः। पुनश्च उवाच तत प्रणम्यतं विप्रं प्रसाद्य सचिनिकाचरः तदुवाचकशेषी शालग्रामगाद्वसी अहर्निशं स एवैनं जपन् सारस्वतं स्तवं देवक्रियारतिर्भूत्वा तपस्तेपे निशाचरः समाराध जगन्नाथं स तत्र पुरुषोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकम् अवाप्तवान्। एतत्ते कथं ब्रह्मन् विष्णो सारस्वतं स्तवं विप्रवक्त्रस्तथा विप्रवक्त्रसयासमे सर्वसत्यासमेरितं य एतत् परमं स्तोत्रं वासुदेवस्य मानवः पठिष्यति स सर्वेभ्यः पापेभ्यो मोक्षमाप्स्यति इति श्रीवामनपुराणे पञ्चाशीतितमोऽध्याय श्रीहरे नमः। श्रीकृष्णगोविन्द हरे हरे श्रीनाथनारायण वासुदेव जिह्वे पिबसामतमेतदेव गोविन्द दामोदर माधवेति। बोलिए श्री वामन अवतार भगवान की जय।